बिम्बोष्ठद्युतिपुञ्जचुम्बनकला शोणाय मानीन ते कामाक्षि समदशाम् आरोढुमाकाङ्क्षते श्रीकामाक्षि मुखेन्दुभूषणमिदं मन्दस्मितं तावकम् नेत्रानन्दकरं तथाहि मकरो गच्छेद्यथा शीतं देवि तथा यथा हिमजलम् सन्तापमुद्रास्पदम् श्वेतं किञ्च तथा यथा मलिनतां धत्ते च मुक्ता मणिः त्वन्मन्दस्मितमञ्जरीं प्रसृमरां कामाक्षि चन्द्रातपम् सन्तः सन्ततमामनन्त्यमलता लक्ष्यते अस्माकं न धुनोति तापमधिकं धुनोति नाभ्यन्तरम् ध्वान्तम् दत् खलु दुःखिनो वयममि केनेति नो विद्महे नम्रस्य प्रणयप्ररोहकलहः छेदाय पादाब्जयोः मन्दं चन्द्रकिशोरशेखरमणेः कामाक्षि ते बन्धूकप्रसव श्रियं जितवतो बंहीयसीं तादृशीं बिम्बोष्ठस्य रुचिं निरस्य हसिता ज्योत्स्नावयस्यायते मुक्तानां परिमोचनं विदधतः तत्प्रीतिनिष्पादिनी भूयो दूरत एव धूतमरुतः तत्पालनं तन्वती उद्भूतस्य जलान्तराद विरतं तद्दूरतां जग्मुषी कामाक्षि तव कथं कम्बोस्तुलामश्नुते श्रीकामाक्षि तव स्मितद्युतिधरी वैदग्देलायितम् पश्यन्तोऽपि निरन्तरं सुविमलम् मन्या जगन्मण्डले लोकं हासयितुं प्राकाश्यमातन्वते। प्राकाश्यमातन्वती मन्दाक्षम् विरहय्यवस्तु विभवम् मन्दारचन्द्रादयः क्षीराब्धेरपि शैलराजतनये त्वन्मन्दहासस्य च श्रीकामाक्षि वलक्षिमोदय निधेः किञ्चिद्भिदाम् ब्रूमहे एकस्मै पुरुषाय देवि सददौ लक्ष्मीं कदाचित् पुरा सर्वेभ्योऽपि ददात्यसौ दुत्सतम् लक्ष्मीं च वागीश्वरी श्रीकाञ्चीपुररत्नदीपकलिके तान्येव विश्वान्तरे चाकोराणि चराचरेश्वरि परम् धन्यानि मन्यामहे कम्पातीरकुटुम्बचङ्क्रमकला चुञ्चूनि चञ्चूपुटैः नित्यं यानि तव स्मितेन्दुमहसाम् आस्वादमातन्वते शैत्यप्रक्रममाश्रितोऽपि नमतां जाड्यप्रधां धूनयन् राघव्यञ्जनपेशलोऽपि गिरिशे वैमल्यमुल्लासयन्

यद्वैदग्ध्यमुखेन मन्मथरिपुं सम्मोहयन्त्यञ्जसा श्रीकामाक्षि तव स्मिताय सततं तस्मै नमस्कुर्महे